नमस्ते। शुभसमाचारः, यदा चञ्चल न्यूज़ तस्य 17 वर्षाणि अतीतानि पूर्णानि जातानि, तदर्थं वयं संस्कृतभारती कच्छ जनाः कोटिशः अभिनन्दनानि दद्मः। अद्य चञ्चल न्यूज़ ते जनाः 18 वर्षे प्रविशन्ति, तेभ्यः वयं शुभकामनाः दद्मः। चञ्चल न्यूज़ प्रायः संस्कृतभारत्याः सहयोगं करोति, यत्र कुत्रापि संस्कृतभारत्याः कार्यक्रमः भवति तत्र तेषां संवाददातारः, तेषां पत्रकारजनाः आगच्छन्ति, ते अस्माकं संस्कृतकार्यक्रमस्य प्रसारणं नित्यं कुर्वन्ति। अतः वयं तेषां धन्यवादं मन्यामहे। संस्कृतभारती कच्छ पक्षतः वयं सर्वे च अस्माकं संस्कृतभारती कच्छ प्रदेशस्य अध्यक्षः श्री अमितभाई गोर महोदयः चञ्चल न्यूज़ तस्य सर्वेभ्यः संवाददातृभ्यः पत्रकारेभ्यः कोटिशः अभिनन्दनानि वयं सर्वे दद्मः। धन्यवादः।